ओम श्री परमात्मने नमः। अथ गीता ध्यानम्। ओम पार्थाय प्रतिबोधितां भगवता नारायणेन स्वयं व्यासेन ग्रथितां पुराणमुनिना मध्ये महाभारतम् अद्वैतामृतवर्षिणीं भगवतीम् अष्टादशाध्यायिनीम् अम्ब त्वामनुसन्धतामि भगवद्गीते भावद्वेषिणीम्। नमोऽस्तु ते व्यासविशालबुद्धे पुल्लारविन्दायतपत्रनेत्र येन त्वया भारततैलपूर्णः प्रज्वालितो ज्ञानमयः प्रदीपः प्रपन्नपारिजाताय स्तोत्रवेत्रैकपाणये ज्ञानमुद्राय कृष्णाय गीतामृतदुहे नमः। वसुदेवसुतं देवं कंसचानूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुम्। भीष्मद्रोणतटा जयद्रथजला गान्धारनीलोत्पला शल्यग्राहवती कृपेण वहनी कर्णेन वेलाकुला अश्वत्थामविकर्णघोरमकरा दुर्योधनावर्तिनी सोतीर्न खलु पाण्डवै रणनदी कैवर्तकः केशवः पाराशर्यवचः सरोजममलं गीतार्धगन्धोत्कटम् नानाख्यानककेसरं हरिकथा सम्बोधनाबोधितम् लोके सज्जनषट्पदैरहरः पेपीयमानं मुदा भूयाद्भारतपङ्कजं कलिमलप्रध्वंसिनः श्रेयसे मुखं करोति वाचालं पङ्गुल्लङ्घयते गिरिं यत्कृपातमहं वन्दे परमानन्दमाधवम् गीताशास्त्रमिदं पुण्यं यः पठेत् प्रयतः पुमान् विष्णोः पदमवाप्नोति भयशोकादिवर्जितः गीताध्ययनशीलस्य प्राणायामपरस्य च नैव सन्ति हि पापानि पूर्वजन्मकृतानि च मलनिर्मोचनं पुंसां जलस्नानं दिने दिने सकृद्गीताम्बस्य स्नानं संसारमलनाशनम् गीता सुगीता कर्तव्या किमन्नैः शास्त्रविस्तरैः विस्तरैः या स्वयं पद्मनाभस्य मुखपद्माद्विनिश्रुता भारतामृतसर्वस्वं विष्णोर्वक्त्राद्विनिष्पृतं गीता गङ्गोदकं पीत्वा पुनर्जन्म न विद्यते सर्वोपनिषदो गावः दोग्धा गोपालनन्दनः पार्थो वत्स सुधीर्भोक्ता दुग्धं गीतामृतं महत् एकं शास्त्रं देवकी पुत्र गीतम् एको देवो देवकी पुत्र एव एको मन्त्रस्तस्य नामानि यानि कर्मपेकं तस्य देवस्य सेवा शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं
विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिवृद्ध्वा नगम्यं वन्दे विष्णुं भवभयहरं सर्वलोकैकनाथम् यं ब्रह्मा वरुणेन्द्ररुद्रमरुतः स्तुन्वन्ति दिव्यैस्तवैः वेदैः साङ्गपदक्रमोपनिषदैः गायन्ति यं सामगाः ध्यानावस्थिततज्ञतेन मनसा पश्यन्ति यं योगिनः यस्यान्तन्न विदुःसुरासुरगणाः देवाय तस्मै नमः। ॐ श्री परमा तस्मै नमः इति श्री गीताध्यानं सम्पूर्णम्। ॐ श्री परमात्मने नमः। श्रीमद्भगवद्गीता अथ प्रथमोऽध्यायः अर्जुन विषाद योगः। धृतराष्ट्र उवाच धर्मक्षेत्रे कुरुक्षेत्रे समवेतायुयुत्सवः मामकाः पाण्डवश्चैव किमकुर्वत सञ्जय। सञ्जय उवाच दृष्ट्वा तु पाण्डवानीकं व्यूढं दुर्योधनस्तदा आचार्यमुपसङ्गम्य राजा वचनमब्रवीत् पश्यैतां पाण्डुपुत्राणाम् आचार्य महतीं च मूं व्यूढान् द्रुपदपुत्रेण तव शिष्येण धीमता अत्र शूरा महेश्वासा भीमार्जुन समायुधि युधानो विराटश्च द्रुपदश्च महारथः दृष्टकेतुश्चेकितानः काशीराजश्च वीर्यवान् पुरुजित् कुन्तिभोजश्च सैभश्च नरपुङ्गवः युद्धा मनुश्च विक्रान्तः उत्तमौजाश्च वीर्यवान् सौभद्रो द्रौपदेयाश्च सर्व एव महारथाः अस्माकं तु विशिष्टाये तानि बोधद्विजोत्तमं नायका मम सैन्यश्च संज्ञार्थं तान् ब्रवीमि भवान् भीष्मश्च कर्णश्च कृपश्च समतिञ्जयः अश्वत्थाम विकर्णश्च सौमदत्तिस्तथैव च अन्ये च बहवः शूराः मदर्ते त्यक्तजीविताः नानाशस्त्रप्रहरणाः सर्वे युद्धविशारदाः अपर्याप्तं तदास्माकं बलं भीष्माभिरक्षितम् पर्याप्तं त्विदमेतेषां बलं भीष्माभिरक्षितम् अयनेषु च सर्वेषु यदा भागमवस्थिताः भीष्ममेवाभिरक्षन्तु भवन्तः भवन्तः सर्व एव हि तस्यं सञ्जयन् हर्षं कुरुवृद्धः पितामहः सिंहनादौ विनोदश्चै शङ्कं दद्मो प्रतापवान् ततः शङ्काश्च भैर्यश्च पाणवानकगोमुखाः सहसैवाभ्यहन्यन्तः अन्यन्तस शब्दस्तु मूलोऽभवत् ततः श्वेतैर्यैर्युक्ते महती स्यन्दने स्थितौ माधवः पाण्डवश्चैव दिव्यो शङ्कौ प्रदत्मुतुः
पाञ्चजन्यं ऋषिकेशाः देवदत्तं धनञ्जयः पौण्ड्रं दद्मो महाशङ्खं भीमकर्म वृकोधरः अनन्तविजयं राजा कुन्तीपुत्रो युधिष्ठिरः नकुलः सह देवश्च सुघोषमणिपुष्पकौ काश्यश्च परमेश्वासः शिखण्डी च महारथः दृष्टद्युम्नो विराटश्च सत्यकिश्चापराजितः द्रुपदो द्रौपदेयाश्च सर्वशः पृथिवीपते सौभद्रश्च महाबाहो शङ्खं दद्मुः पृथक् पृथक् सघोषो धार्तराष्ट्राणां हृदयानि व्यधरायत् नभश्च पृथिवीं चैव तुमुलो व्यनुनादयन् अथ व्यवस्थितान् दृष्ट्वा धार्तराष्ट्रान् कपिध्वजः पृथ्वी प्रवृत्तेशास्त्रसम्पाते धनुर्यधय पाण्डवः ऋषिकेशान् तथा वाक्यम् इदमाहे महीपते अर्जुन उवाच सेनायुरुभयोर्मध्ये रथं स्थापय मेच्युत एवदेतान् निरीक्ष्येऽहं योद्धुकामा नवस्थितन् कैर्मर्या सह योद्धव्यम् अस्मिन् रणसमुद्यमे युत्स्यामानान् न वेक्ष्यहम् या एतेऽत्र समागताः धार्तराष्ट्रस्य दुर्बुद्धे युद्धे प्रियचिकीर्षवः सञ्जय उवाच एवमुक्तो ऋषिकेशः गुडाकेशेन भारत सेनयोरुभयोर्मध्ये स्थापयित्वा रथोत्तमम् भीष्मद्रोणप्रमुखतः सर्वेषां च महीक्षिताम् उवाच पार्थ पश्यैतां समवेतान् कुरूनिति तत्र पश्येतस्थितान् पार्थ पितॄणा पितामहान् आचार्यन् मातुलान् भ्रातॄन् आचार्य मातुलान् भ्रातॄन् पुत्रान् पौत्रान् सखींस्तथा स्वसुरान् सुहृदश्चैव सेनायुरुभयोरपि तान् समीक्ष्य स कौन्तेयः सर्वान् बन्धूनवस्थितान् कृपया परयाविष्टः विषीदन्तमब्रवीत् अर्जुन उवाच दृष्ट्वेमां स्वजनं कृष्ण युयुत्सुं समुपस्थितं सीदन्ति मम गात्राणि मुखं च परिशुष्यति वेपतुश्च शरीरे मे रोमहर्षश्च जायते गाण्डीवं संसृते हस्तात् त्वक्चैव परिधाह्यते न च शक्नोम्य वस्तातुं भ्रमतीव च मे मनः निमित्तानि च पश्यामि विपरीतानि केशव न च श्रेयोनुपश्यामि अत्वा स्वजनमाह्यवे न काङ्क्षिके विजयं कृष्ण न च राज्यं सुखानि च किन्नो राज्येन गोविन्द किं भोगैर्जीवितेन वा येषामर्थे काङ्क्षितन्नः राज्यं भोगः सुखानि च
त इमेव स्थिता युद्धे प्राणस्तक्त्व प्राणस्त्यक्त्वा धनानि च आचर्य पितरः पुत्रः तदैव च पितामहाः मातुलः श्वाशुरः पौत्रः शाल्याः सम्बन्धिनस्तदा एतान् हन्तुमिच्छामि ज्ञातोऽपि मधुसूदन अपि त्रैलोक्यराजस्य हेतो किन्नु महीकृते निहत्य दातराष्ट्रन्नाः कापि तृस्या जनार्दन पापमेवाश्रयेधस्मान् हथैतान् तथाइनः तस्मान्नरः वयं हन्तुं धार्तराष्ट्रान् स्वबन्धवान् स्वजनं हि कथं हत्वा सुखिनः स्याम माधव यद्यप्येते न पश्यन्ति लोभोपहतचेतसः कुलक्षयकृतं दोषं मित्रद्रोहे च पातकम् कथन्न जेयमस्माभिः पापादस्मान्निवर्तितुं कुलक्षयकृतं दोषं प्रपश्यद्भिर्जनार्दन कुलक्षये प्रणश्यन्ति कुलधर्माः सनातनः कुलधर्माः सनातनः धर्मे नस्ते कुलं कृष्णम् अधर्मो विभत्सितम् अधर्माभिभवत् कृष्ण प्रजुष्यन्ति कुलस्त्रियः स्त्रीषु दुष्टाशु वार्ष्णेय जायते वर्णसङ्करः संकरो नरकैव कुलश्च पतन्ति पितरो ह्येषां लुप्तपिण्डोदक क्रियः दोषैरेत्यक् कुलज्ञानं वर्णसङ्करकारकैः उच्चाद्यन्ते जातिधर्माः कुलधर्मश्च शाश्वताः उत्सन्न कुलधर्माणां मनुष्याणां जनार्दन नरके नियतौ वासाः भवतीत्यनुशुश्रुम अहो बत महत्पापं कर्तुं व्यवस्थिता वयं यद्राज्यासुको लोभेन हन्तुं मुद्यताः यदि मामाप्रतिकारम् अशस्त्रपाणयः धार्तराष्ट्ररणे हन्युं तन्मे क्षेमतरं भवेत् सञ्जय उवाच एवमुक्त्वार्जुनः सङ्ख्ये रथोपस्थ उपाविशत् विसृज्य सशरन् चापं शोकसंविघ्नमानसः ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे अर्जुनविषादयोगो नाम प्रथमोऽध्यायः। ॐ श्री परमात्मने नमः। श्रीमद्भगवद्गीता अथ द्वितीयोऽध्यायः योगः
सञ्जय उवाच तं तदा कृपयाविष्टम् अश्रुपूर्णकुलेक्षणं विषीदन्तमिदं वाक्यम् उवाच मधुसूदनः। श्रीभगवानुवाच कुतस्त्वकश्मलमिदं विषे समुपस्थितम् अनार्यजुष्टमस्वर्ग्यम् अकीर्तकरमर्जुन क्लैब्यं मास्मगं पार्थ न न तत्त्वयुपपद्यते क्षुद्रं हृदयं दौर्बल्यं त्यक्त्वोत्तिष्ठ परन्तप कथं भीष्ममहं अर्जुन उवाच कथं भीष्ममहां साङ्ख्ये द्रोणं च मधुसूदन इषुभिः प्रतियोत्स्यामि पूजार्हरि सूदन गुरु गुरूणि हत्वा हि महान् भावान् श्रेयो भोक्तं भैक्षमहीह लोके हत्वार्थकामांस्तु गुरूणि हैव भुञ्जीय भोगान् रुधिरे प्रतिघ्रान् नाच्छैचित्मिच्छचरन्नो गरीयः यद्वा जयाम यदि वा नो जयायुः यानेव हत्वा न जिजीविषामः तेव स्थिताः प्रमुखे धार्तराष्ट्राः कार्पण्यदोषोपहत् स्वभावः पृच्छामि त्वां धर्मसम्मूढचेताः यच्छ्रेयस्यानिश्चितं ब्रूहि तन्मे शिष्येस्तेऽहं शाधिमां त्वां प्रपन्नम् न हि प्रपश्यामि ममापमनुद्यात् यच्चोकमुच्चोषणमिन्द्रियाणाम् अवाप्य भूमावपस्पत्नमृतं राज्यं सुरामापि राज्यं सुराणामपि चाधिपत्यम्। सञ्जय उवाच एवमुक्त्वा ऋषिकेशं गुडाकेशः परन्तप न योत्स्या इति गोविन्दम् उक्त्वा तूष्णीं बभूवः। तमुवाच ऋषिकेशः प्रहसन्निव भारत सेनयोरुभयोर्मध्ये विषीदन्तमिदं वचः। श्रीभगवानुवाच अशोच्यननव्यशोचस्त्वं प्रज्ञावादंश्च भाषसे गतासून् च नानुशोचन्ति पण्डिताः न त्वेवहं जातु नासं न त्वन्नेम जनाधिपा न चैव न भविष्यामः सर्वे वयमतः परम् देहिनोऽस्मिन् यथा देहे कौमाराय यौवनञ्जरा तदा देहान्तरं प्राप्तिः धीरस्तत्र न मुह्यति मात्रस्पर्शास्तु कौन्तेय शीतोष्णसुखदुःखदा अगमपायनो नित्याः तां तां स्थितिक्षस्व भारत यं हि न व्यथयन्ते ते पुरुषं पुरुषर्षभ समदुःखसुखं धीरं सोमृतत्वय कल्मते न सतो विद्यते भावः न भावो विद्यते सतः उभयोरपि दृष्ट्वान्तः त्वनयोस्तित्वदर्शिभिः अविनाशी तु तद्विद्धि येन सर्वमिदं ततं विनाशमुव्ययस्यास्य न कश्चित् कर्तुमर्हति।
अन्तवन्त इमे देहे देह नित्यस्योक्तः शरीरिणः अनाशिनो प्रमेयस्य तस्माद्युध्यस्व भारत यम् एन वेति हन्तारम् यश्चनं मन्यते हतम् उभौ तौ न विजानीतः नायं महन्ति न हन्यते न जायते म्रियते व कदाचित् नायं भूत्वा भविता व न भूयः अजो नित्यः शाश्वतोऽयं पुराणः न न हन्यन्ते हन्यमाने शरीरे वेदाविनाशिनं नित्यम् अयेन मजमव्ययम् कथं स पुरुषः पार्थ कं घातयति हन्तिकम् वांसांसि जीर्णानि यथा विहाय नवानि गृह्णन्ति नरोपराणि तथा शरीराणि विहाय जीर्णान् नन्यानि संयन्ति नवानि देहि नैनं चिन्दन्ति शस्त्राणि नैनं दाहति पावकः न चैनक्येधयन्त्यापः न शोषयति मारुतः अच्छेद्योऽयमध्याव्ययम् अक्लेद्यो शोष्य एव च नित्यः सर्वगतस्थाणुः अचलोऽयं सनातनः अव्यक्तोऽयमचिन्त्योऽयम् अविकार्योऽयमुच्यते यमुच्यते तस्मादेव विदित्तैवं नानुशोचितुमर्हसि कथचैनं नित्यजातं नित्यं वा मनुष्येमृतम् तदापि त्वमहाबाहो नैवं शोचितुमर्हसि जातस्य हि ध्रुवो मृत्युः ध्रुवं जन्म मृतस्य च तस्मादपरिहार्येते न त्वं शोचितुमर्हसि अव्यक्तादीनि भूतानि व्यक्तमद्यानि भारत अव्यक्तनिधनान्येव तत्र का परिदेवना आश्चर्यवत् पश्यति कश्चिदेनम् आश्चर्यवद्वद्धति तथैव चान्यः आश्चर्यवच्चैनमन्यः शृणोति श्रुत्वाप्येन वेद न चैव कश्चित् देहि नित्यमवाद्योऽयं देहे सर्वस्य भारत तस्मात् सर्वाणि भूतानि न त्वं शोचितुमर्हसि स्वधर्मापि चावेक्ष्य नाविकम्पितुमर्हसि धर्मादियुद्धश्रेयोऽन्यत् क्षत्रियस्य न विद्यते यदृच्छाय चोपपन्नं स्वर्गाद्वारमपावृतम् सुखिनः क्षेत्रियः पार्थ लभन्ते युद्धमीदृशम् अत चेत्त्वमिमं धर्म्यं सङ्ग्रामं न करिष्यसि ततस्याधर्मकीर्तिं च हित्वा पापमवाप्स्यसि अकीर्तिं चापि भूतानि कथयिष्यन्ति ते व्ययाम् सम्भावितस्य चाकीर्तः मरणादतिरिच्यते भयाद्रणादुपरितं मुच्यन्ते त्वां महारथाः
येषां च त्वं बहुमतः भूत्वा यस्यासि लाघवम् अवच्यावाद्यांश्च बहून् विधश्यन्ति तावहिताः निन्दन्तस्तव सामर्थ्यं ततो दुःखतरन्नु किम् हतो हतो वा प्राप्स्यसि स्वर्गं जित्वा वा भोक्ष्यसे महीम् तस्मादुत्तिष्ठ कौन्तेय युद्धाय कृतनिश्चयः सुखदुःखे समे कृत्वा लाभौ लाभो जयाजय यो ततो युद्धाय युज्यस्व नैवं पापमवाप्स्यसि एषा ते विहिता साङ्ख्ये बुद्धिर्योगे त्विमां शृणु बुद्ध्या युक्तो यया पार्थ कर्मबन्धं प्रहस्यसि नेह विक्रमनाशोऽस्ति प्रत्यवायो न विद्यते स्वल्पमाप्यस्य धर्मस्य त्रायते महतो भयात् व्यवसायात्मिका बुद्धिः एकेह कुरु नन्दन बहुशाखा ह्यनन्ताश्च बुद्धियो व्यवसायिनाम् यामिमां पुष्पिता वाचम् प्रवदन्त्यविपश्चितः वेदवादाताः पार्थ नान्यदस्तीति वादिनः कामात्मानः स्वर्गपराः जन्म कर्म फलप्रदाम् क्रियाविशेषबहुलां भोगैश्वर्यगतिं प्रति भोगैश्वर्यप्रसक्तानां तया प्रभुत चेतसाम् व्यवसायात्मिका बुद्धिः समधौ न विधीयते त्रैगुण्यविषया वेदाः निस्त्रैगुण्यो भवार्जुन निर्द्वन्द्वो सत्यस्तः निर्योगक्षेम आत्मवान् यावानर्ध उदपाने सर्वतः सम्प्लुतोदके तावान् सर्वेषु वेदेषु ब्रह्माणस्य विजानतः कर्मण्येवाधिकारस्ते मा फलेषु कदाचन मा कर्मफलहेतुर्भुः मा ते सङ्गोऽस्त्वकर्मणि योगस्थः कुरु कर्माणि सङ्गं त्यक्त्वा धनञ्जय सिद्ध्या सिद्ध्योः समो भूत्वा समत्वयोग उच्यते दूरेण ह्यवरं कर्म बुद्धियोगाध धनञ्जय बुद्धौ शरणमन्विच्य कृपाणः फलहेतवः बुद्धयुक्तो जहतीह उभय सकृत दुष्कृते तस्मद्योगाय युज्यस्व योगस्कर्मसु कौशलम् कर्मजं बुद्धियुक्ता हि फलं त्यक्त्वा मनुष्यणः जन्मबुद्धवि विनर्मुक्तः पदं गच्छन्त्यनामयम् यदा ते मोहकलिलं बुद्धिर्व्यासते बुद्धिर्व्यतितरिष्यति तदा गन्तासि सर्वेदं श्रोतव्यस्य श्रुतस्य च श्रुतिविप्रतिपन्ना ते यदा स्थास्यति निश्चला समाधावाचला बुद्धिः तदा योगमाप्यसि अर्जुन उवाच स्थितप्रज्ञस्य का भाषा समाधिस्थिस्य केशव स्थितधिं किं प्रभाषेत किमासीत व्रजेत किम् श्रीभगवानुवाच
प्रजहाति यथा के कामान् सर्वं पाठमनोगताम् आत्मन्येवात्मना तुष्टः स्थितप्रज्ञस्य दोच्यते दुःखेष्वनुद्विग्नमनाः सुखेषु विगतस्पृहः वीतरागभयक्रोधः स्थितधीर्मुनिरुच्यते यः सर्वत्र नभिस्नेहः ततत्प्राप्य शुभाशुभम् नाभिनद्धि न द्वेष्टि तस्य प्रज्ञा प्रतिष्ठिता यदा संहारते चायं कूर्मोऽङ्गानीव सर्वशः इन्द्रियाणीन्द्रियार्थेभ्यः तस्य प्रज्ञा प्रतिष्ठिता विषया विनिवर्तन्ते निराहारस्य देहिनः रसवर्ज्यं रसोऽप्यस्य परं दृष्ट्वा निवर्तते यततो ह्यपि कौन्तेय पुरुषस्य विपश्चितः इन्द्रियाणि प्रमाथीनि हरन्ति प्रसभं मनः तानि सर्वाणि संयम्य युक्त आसीत मत्परः वशे हि यस्येन्द्रियाणि तस्य प्रज्ञा प्रतिष्ठिता ध्यायतो विषयन् पुंसः संगस्तेषुपजायते संगस्तेषुप उपजायते संग कामात् क्रोधोऽभिजायते क्रोधात् भवति सम्मोहः सम्मोह विषवियुक्तैस्तु विषयानिन्द्रियैश्चरन् आत्मवशैर्विधेयात्मा प्रसादमधिगच्छति प्रसादे सर्वदुःखानां अनेरस्योपजायते पुनन् प्रसन्नचेतसो ह्यासु बुद्धिः पर्यवतिष्ठते नास्ति बुद्धिर्युक्तस्य न च युक्तस्य भावना न चाभाव यतः शान्तिः अशान्तस्य कुतः सुखम् इन्द्रियाणामपि महि चरिताम् यन्मनो नो विधायते तदस्य हन्ति प्रज्ञम् वायुर्नावामिवाम्भसि तस्माद्यस्य महाबाहो निर्गृहीतानि सर्वशः इन्द्रियाणीन्द्रियार्थेभ्यः तस्य प्रज्ञा प्रतिष्ठिता या निशा सर्वभूतानां तस्यां जागर्ति संयमी यस्यां जागृति भूतानि सा निशा पश्यतो मुनेः अपूर्यमाणामचलप्रतिष्ठं समुद्रमापः प्रविशन्ति यद्वत् कामायं प्रविशन्ति सर्वे स शान्तिमाप्नोति न कामकामी विहाय कामान् यः सर्वान् पुमांश्चरति निःस्पृहा निर्ममो निरहङ्कारः स शान्तिमधिगच्छति एषा ब्रह्मस्थितिः पार्थ नैनं प्राप्य विमुह्यति
स्थित्वास्यमन्तकालेऽपि ब्रह्मनिर्वाणमुच्यते। ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे साङ्ख्ययोगो नाम द्वितीयोऽध्यायः। ॐ श्रीपरमात्मने नमः। श्रीमद्भगवद्गीता अथ तृतीयोऽध्यायः। कर्मयोगः। अर्जुन उवाच जायसे चेत् कर्मणस्ते यथा बुद्धिर्जनार्दन तत्किं कर्माणि घोरे मां जयसि केशव। व्यामिश्रेव वाक्येन बुद्धिं मोहयसीव मे। तदेकं वद निश्चत्ये नेन मेन श्रेयोऽहमाप्नो मयाम्। श्रीभगवानुवाच लोकेऽस्मिन् विविधा निष्ठाः पुरा प्रोक्ता मया नघ। ज्ञानयोगेन साङ्ख्येन कर्मयोगेन योगिनाम्। न कर्माण मनरम्भात् नैष्कर्म्यं पुरुषोऽश्नुते। न च सन्न्यासनादेव सिद्धिं गच्छति। न हि कश्चित् क्षणमपि जातु तिष्ठत्य कर्मकृत्। कार्यते ह्यवशः कर्म सर्वः सम्प्लुतोदकि सर्वं सर्व सर्वप्रकृतिजैर्गुणे। कर्मेन्द्रियेणि संयम्य य आस्ते मनसा स्मरन् इन्द्रियार्थेन विमूढात्मा चरस् उच्यते। विद्याचरः स उच्यते यस्त्विमन्द्रियाणि मनसा म्यारभ्यतेऽर्जुन। कर्मेन्द्रियैः योगम् असक्तः स विशिष्यते। नियतं कुरु कर्म त्वं कर्मजायो ह्यकर्मणः। शरीरायत्र पिचते न प्रसिद्ध्याथ कर्मणः। यथार्थात् कर्मणोऽन्यत्र लोकोऽयं कर्मबन्धनः। तदार्थकं कर्म कौन्तेय मुक्तसङ्गः समाचर। सः यज्ञः प्रजा स्पृहस्व पुरोवाच प्रजापतिः। अनेन प्रसविष्यध्वम् एषावोत्सृष्टकामधुक्। देवान् भवयातानेन ते देव भवायन्तु वः। परस्परं भावयन्तः श्रेयः परं वापस्यथ। इष्टान् भोगान् हि वो देवाः दास्यन्ति यज्ञभाविताः। तैर्दत्तान्न प्रथमेभ्यः यो भङ्क्ते स्तन एव सः। यज्ञाशिष्टशनिः सन्तः मुच्यते सर्वकिल्बिषैः। भुञ्जते ते त्वगं पापः ये पचन्त्यात्म कारणात्। अन्नद्भवन्ति भूतानि प्रजाधन्
सम्भावः यज्ञात् भवति पर्जन्यः यज्ञः कर्म समुद्भवः कर्म ब्रह्मोद्भवं वेदि ब्रह्म कर्म समुद्भवम् तस्मात् सर्वगतं ब्रह्म नित्ययज्ञे प्रतिष्ठतम् एवं प्रवर्तितं चक्रं नानुवर्तय तिहयः अघायुरिन्द्रियारामः योगं स योगं पात सज्जीवत जीवति यस्त्वात्मरतिरेव स्यात् आत्मतृप्तश्च मानवः आत्मनेव च सन्तुष्टः तस्य कार्यं न विद्यते नैव तस्य कृतेनार्थः न कृतेनः कश्चन न चस्य सर्वभूतेषु कश्चिदर्थस्वाश्रयः तस्मादसक्तः सततं कार्यं कर्म समाचर असक्तो ह्यचरन् कर्म परमाप्नोति पुरुषः कर्मण्यैव हि संसिद्धिम् अस्थिता जनकादयः लोकसङ्ग्रहमेवापि सम्पश्यन् कर्तुमर्हसि यद्यदाचरितश्रेष्ठः तथा देवेतरो जनः सयत् प्रमाणं कुरुते लोकस्थनो वर्तते न मे पातास्ति कर्तव्यं त्रिषु लोकेषु किंचन नान्नवप्तिमावाप्तव्यं वर्त एव च कर्मणि यदि ह्यं न वर्तन्ते यं जातो कर्मण्येतन्द्रियतः मां वर्तमानुवर्तन्ते मनुष्या पार्थ सर्वशः उत्सीदेयुरिमे लोकः न कुर्वन् कर्म चेदहम् सत्कर्यस्य च कर्ता स्याम् उपह्यन्यमिमाः प्रजः शक्ताः कर्मण्य विद्वांसः यथा कुर्वन्ति भारत कुर्याद्विद्वांस्तथा सक्तः चिकीर्षु लोकसंग्रहम् न बुद्धिभेदन्त जनयेत् अज्ञानं कर्मसङ्गिनम् जोषयेत् सर्वकर्माणि विद्वान् युक्तः समाचरन् प्रकृते क्रियमाणानि गुणैः कर्माणि सर्वशः अहङ्कार विमूढात्मा कर्तहमिति मन्यते तत्त्वावित्तु महाबाहो गुणकर्म विभागयोः गुणागुणेषु वर्तन्ते इति मत्वा न सज्जते प्रकृते गुणसम्मूढः सज्जन्ते गुणकर्मसु तान् कृत्स्ना विधो मन्धान् कृत्स्ना विन्न विचालयेत् मयि सर्वाणि कर्माणि सन्न्यास्याद्या आत्मचेतसा निराशीर्निर्मोहो भूत्वा मुद्यस्व विगतज्वरः ये मे मतमिदं नित्यम् अनुनितिष्ठति मानवाः श्रद्धावन्तो न सूयन्तः मुच्यते
तेऽपि कर्मभिः एते तदभ्यस्यूयन्तः नानुतिष्ठन्त मे मतम् सर्वज्ञानविमूढांस्तान् विद्धि विद्धि नष्टा न चेतसः सदृशं चेष्टते श्वासः ज्ञानवानपि प्रकृतिं यान्ति भूतानि निग्रहाय किं करिष्यति निग्रहं किं करिष्यति इन्द्रियस्येन्द्रियास्यार्थे रागद्वेष्या रागद्वेषवसिष्ठते तयोर्नव समाक्षेत् तोष्यस्य परिपन्थिनो श्रेयान् स्वधर्मो विगुणः परधर्मात् स्वनुष्ठितात् स्वधर्मे निधनं श्रेयः परधर्मो भयावह अर्जुन उवाच अत केन प्रयुक्तोऽयं पापञ्चरिति पुरुषः अन्यच्छन्नपि वार्ष्णेय बलादेव नियोजितः श्रीभगवानुवाच काम एष क्रोध एषः रजोगुणसमुद्भवः महाशनो महापाप्मा विद्ये नमिष वैरिणम् धूमेन व्रियते वह्निः यथा धर्म मलेन च यथोल्चेन वृत्तोर्गर्भः तथा तेन मावृतम् आवृतस्ज्ञानमेतेन ज्ञानिनो नित्यवैरिणा कामरूपेण कौन्तेय दुष्पुरेण नलेन च इन्द्रियाणि मनोबुद्धिः अस्यधिष्ठा न मुच्यते एतैर्विमोह यत्सेषः ज्ञानमावृत्य देहिनम् तस्मात् त्वमिन्द्रियाण्याधौ नियम्य भारतर्षभ पाप्मनं प्रजाहित्येनं ज्ञानविज्ञाननाशनम् इन्द्रियाणि पराण्यहमुः इन्द्रियेभ्यः परं मनः मनसस्तु परा बुद्धिः यो बुद्धेः परतस्तु सः एवं बुद्धेः परं बुद्ध्वा संस्तभ्यत्मानमात्मना जहि शस्त्रं महाबाहो कामरूपं दुरासदम् ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे कर्मयोगो नाम तृतीयोऽध्यायः। ॐ श्री परमात्मने नमः। अथ चतुर्थोऽध्यायः ज्ञानकर्मसन्न्यासयोगः। श्रीभगवानुवाच इमं विवस्वते योगं प्रोक्तवानः माव्ययम् विवस्वन्मनवे प्राह मनुरीक्ष्वा ब्रवीत् एवं परम्परा प्राप्तम् इमं राज्यस्य यो विदुः सकालेन महता योगो नष्ट परन्तप स एवायं मया तेद्य
योगप्रोक्तः पुरातनः भोक्तसि मे सखा चेति रहस्यं हेत्यु तदुत्तमम्। अर्जुन उवाच परं भवतो जन्म परं जन्म विवस्वतः कथमेतद्विजानीयाम् त्वमादौ प्रोक्तवानिति। श्रीभगवानुवाच बहुनि मे व्यतीतानि जन्मानि तव चार्जुन तान्येहं वेद सर्वाणि न त्ववेत्थ परन्तप अजोऽपि व्ययात्मा भूतानिमीश्वरोऽपि सन् प्रकृतिं स्वामिधिष्ठाय सम्भवाम्यत्म मायया यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानमधर्मस्य तदात्मानं सृजाम्यहम् परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्म संस्थापनार्थाय सम्भवामि युगे युगे। जन्म कर्म च एदित्यम् एवम् एवैयो वेति तत्त्वतः त्यक्त्वा देहं पुनर्जन्म नैति मामेति सोऽर्जुन नीतरागभयक्रोधाः मन्मया मामुपाश्रिताः बहुवो ज्ञानतपसा पूता पूता मद्भवमागताः ये यथा मां प्रपद्यन्ते तंस्तथैव भजाम्यहम् मामपरमाणु वर्तन्ते मनुष्यः पार्थ सर्वशः काङ्क्षतं कर्म काणां सिद्धिं यजन्त इह देवताः क्षिप्रं हि मनुष्ये लोके सिद्धिर्भवति कर्मजा चातुर्वर्णं मया सृष्टं गुणकर्म विभागशः तस्य कर्तरमपि मां विद्यकर्तारमव्ययम् नामं कर्माणि लिम्पन्ति न मे कर्मफले स्पृहा इति मां योऽभिजानेति कर्मभिर्न स बाध्यते एवं ज्ञात्वा कृतं कर्म पूर्वैरपि मुमुक्षुभिः कुरु कर्मैव तस्मात् त्वं पूर्वतरं कृतं किं कर्म किमकर्मेति कवयोऽप्यत्र मोहिताः तते कर्म प्रवक्ष्यामि यथा ज्ञात्वा मोक्षसे शुभात् कर्मणो ह्यपि बोधव्यं च विकर्मणः अकर्मणश्च बोधव्यं गहना कर्मणो गतिः कर्मण्या कर्म यः पश्येत् अकर्माणि च कर्म यः स बुद्धिमान् मनुष्येषु स युक्तः कृत्स्न कर्मकृत् यस्य सर्वे समारम्भः कामसङ्कल्पवर्जिताः ज्ञानाग्निदग्धकर्माणां तमाहुः पण्डितं बुधाः त्यक्त्वा कर्मफलं सङ्घं नित्यतृप्तो निराश्रयः कर्मण्याभिप्रवृत्तोऽपि नैव किञ्चित् करोति सः निराशीर्यचित्तात्मा त्यक्त्वा सर्वपरिग्रह शारीरं केवलं कर्म कुर्वन्नोप्ति किल्बिषम् यदृच्छालाभसन्तुष्टः द्वन्द्वातीतो विमत्सरः समसिद्धावसिद्धो च कृत्यापि न विबध्यते गतसङ्गस्य मुक्तस्य ज्ञानावस्थितचेतसः
यज्ञाय च चरितस्कर्म समग्रं प्रविलीयते ब्रह्मार्पणं ब्रह्मविः ब्रह्मज्ञो ब्रह्म अनाहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मा कर्म समाधिना दैवमेवापरे यज्ञं योगिनः पर्युपसते ब्रह्मज्ञावपरे यज्ञं यज्ञेनैवोपजुह्वति श्रोत्रादीनिन्द्रियाण्यान्ये संयमाग्निषु जुह्वति शब्दादीन् विषयान्यन्ये इन्द्रियाग्निषु जुह्वति सर्वाणीन्द्रियकर्माणि प्राणाकर्माणि चापरे आत्मसंयमयोगाग्नौ जुह्वति ज्ञानदीपिते द्रव्ययज्ञस्तपो यज्ञः योगयज्ञस्तथा परे स्वाध्यायज्ञयज्ञश्च यतयः संसितव्रताः आपने जुह्वति प्राणं प्राणे पानं तथा परे प्राणापानगतिरुद्ध्वा प्राणायामपरायणाः अपरे नियताहारः प्राणेषु जुह्वति सर्वेपेते विघ्नविदः यज्ञक्षिपितकल्मषाः यज्ञशिष्टमृतभुजः यान्ति ब्रह्म सनातनं नायल्लोकोऽस्त्यज्ञस्य कुतोऽस्म्यः कुरु सत्तमम् एवं बहुविधा यज्ञः वितता ब्रह्मणो मुखे कर्मजान् विद्धि तान् सर्वान् एवं ज्ञात्वा विमोक्ष्यसे श्रेयान् द्रव्यमायद्यज्ञत् ज्ञानायज्ञः परन्तप सर्वं कर्माखिलं पार्थ ज्ञाने परिसमाप्यते तद्विद्धि प्रणिपातेन परिप्रश्नेन सेवया उपदेक्ष्यन्ति ते ज्ञानं ज्ञानेनस्तद्वदर्शिनः यज्ञात्वा न पुनर्योमहम् एवैयस्यासि पाण्डव येन भूतन्यशेषण द्रक्ष्यस्यात्मन्योधो मयि अपि चेदसि पाप्येभ्यः सर्वेभ्यः पापकृतं सर्वां ज्ञानप्लवेनैव वृजिनं सन्तरिष्यसि यथैदांसि समिधोऽग्निः भस्मसात् कुरुतेऽर्जुन ज्ञानाग्निः सर्वकर्माणि भस्मात् कुरुते तथा न हि ज्ञानेन सदृशं पवित्रमिह विद्यते तत्स्वयं मयि योगः सिद्धः कालेनात्म विन्धति श्रद्धावाल्लभते ज्ञानं तत्परः संयतेन्द्रियः ज्ञानलब्ध्वा परं शान्तिम् अचिरेणाधिगच्छति अज्ञाश्च श्रद्धधनाश्च संशयात्म विनश्यति नायल्लोकोऽस्तिन् परः न सुखं संशयात्मनः योगः संन्यास्तः कर्माणां ज्ञानसञ्चिन्न संशयम् आत्मवन्तन्न कर्माणि निबन्धन्ति धनञ्जय तस्मज्ञानसम्भूतं हृत्स्थं ज्ञानसिनात्मनः चैत्वन्न संशय योगम् अतिष्ठोत्तिष्ठ भारत। ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्याया योगशास्त्रे
श्रीकृष्णार्जुन संवादे ज्ञानकर्म संन्यास योगो नाम चतुर्थोऽध्यायः। ओम श्री परमात्मने नमः। श्रीमद्भगवद्गीता अथ पंचमोऽध्यायः। कर्मसन्न्यासयोगः। अर्जुन उवाच सन्न्यासः कर्मणः कृष्ण पुनर्योगं च संससि यच्छ्रेय एतयोरेकं तन्मे ब्रूहि सुनिश्चितम्। श्रीभगवानुवाच सन्न्यासं कर्मयोगश्च निःश्रेयस्त निःश्रेयस्का निःश्रेयस्का निःश्रेयस्करावुभौ तयोस्तु कर्म संन्यासात् कर्मयोगो विशिष्यते। ज्ञानयस्नित्य सन्न्यासी यो न द्वेष्टि न काङ्क्षति निर्द्वन्द्वो हि महाबाहो संकं बन्धात् प्रमुच्यते। साङ्ख्ययोगो वृद्धग्बालाः प्रवदन्ति न पण्डिताः एकमप्यास्थितः सम्यक् उभयोर्विन्दते फलम्। यस्याङ्क्यः प्राप्यते स्थानम् तद्योगैरपि गम्यते। एकं साङ्ख्यं च योगं च यः पश्येति स पश्यति। सन्न्यासस्तु महाबाहो दुःखमाप्तु मयोगतः योगयुक्तो मुनिर्ब्रह्मः न चिरेणाधिगच्छति। योगयुक्तो विशुद्धात्मा विजितात्मा जितेन्द्रियः सर्वभूतात्मा कुर्वन्नपि न लिप्यते। नैव किञ्चित् करोमीति युक्तो मन्यते तत्वित् पश्यन् शृण्वन् स्पृशन् जिघ्रन् अस्वन् गच्छन् स्वपन् स्वसन् प्रलपन् विसृजन् गृहन् अन्मिषन् निमिषन्नपि इन्द्रियाणीन्द्रियार्थेषु वर्तन्ते इति धारयन् ब्रह्मणा ध्याय कर्माणि सङ्गं त्यक्त्वा करोति यः लिप्यते न स पापेन पद्मपत्रमिवाम्भसा। कायेन मनसा बुद्ध्या केवलैरिन्द्रियैरपि योगकर्म कुर्वन्ति सङ्गं त्यक्त्वात्मशुद्धये। युक्तः कर्मफलं त्यक्त्वा शान्तिमाप्नोति नैष्ठिकीम्। युक्तः कामकारेण फलेषु शक्तो निबध्यते। सर्वकर्माणि मनसा सन्न्यास्यस्थि सुखवसि। नवद्वारे पुरे देहि नैव कुर्वन्न कारयन् न कर्तृत्वं न कर्माणि लोकस्य सृजति प्रभुः। न कर्मफलसंयोगं स्वभावस्तु प्रवर्तते। न दते कस्यचित् पापं न चैव सुकृतौ विभुः। अज्ञानेन वृतं ज्ञानं तेन मुह्यन्ति जन्तवः। ज्ञानेन तु तद्धज्ञानं येषां नासितमात्मनः तेषामादित्यवत् ज्ञानं प्रकाशयति तत्परम्। तद्बुद्धयस्तदात्मानः तन्निष्ठास्तत्परायणाः गच्छन्त्या पुनरावृत्तिं ज्ञानानिर्धूतकल्मषाः। विद्या विनय संपन्ने ब्रह्माणि गविहस्तिनि शुनि चैव स्वपाके च पंडिताः
समदर्शिनः इहैव तैर्जन्तः सर्गः येषां साम्ये स्थितौ मनः निर्दोषं हि सं ब्रह्म तस्माद्ब्रह्माणि ते स्थिताः न प्रहृष्येत् प्रियं प्राप्य नोद्विजन्त प्राप्य चाप्रियम् स्थिरबुद्धिरसं सम्मूढा मूढः ब्रह्मविब्रह्मणे स्थितः भाष्यस्पर्शेष्व शक्तात्मा विन्दात्यात्मानि यत् सुखं स ब्रह्मा योगयुक्तात्मा सुखमक्षयमाश्नुते यहि संस्पर्शजा भोगः दुःखयूनय एव ते तद्यन्तवन्तः कौन्तेय नातेषु रमते बुधः शक्नोति हैव यस्सोढम् प्राक्शरीर विमोक्षणात् काम काम क्रोधोर्भव भववेगम् स युक्तः सुखी नरः योऽन्तः सुखोऽन्तरारामः तदान्तर्योऽथिरेव यः स योगी ब्रह्मनिर्वाणम् ब्रह्मभूतोऽधिगच्छति लभन्ते ब्रह्मनिर्वाणम् ऋषयः क्षीण कल्मषाः छिन्नद्वाधा यथात्मानः सर्वभूता हिते रताः कामक्रोधवियुक्तानां यतीनैयतचेतसाम् अभितो ब्रह्मनिर्वाणं वर्तते विदितात्मनां स्पर्शं कृत्वा बहिर्बाह्यन् चक्ष्णुश्चैवान्तरे भ्रुवो प्राणापानौ समो कृत्वा नासाभ्यन्तरचारिणाौ यत्तेन्द्रिया मनोबुद्धिः मुनिर्मोक्ष परायणाः परा परायणः विगतेच्छा भयक्रोधः यः सदा युक्त एव सः भोक्तैर्यज्ञतपसां सर्वलोकमहेश्वरं सुहृदं सर्वभूतानां ज्ञात्वा मां शान्तिमृच्छति। ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे कर्मसन्न्यासयोगो नाम पंचमोऽध्यायः। ओम श्री परमात्मने नमः। अथ षष्ठोऽध्यायः आत्मसंयमयोगः। श्रीभगवानुवाच अनाश्रितः कर्मफलं कार्यं कर्म करोति यः स सन्न्यासी च योगी च न निरग्निः च क्रियः यं सन्न्यासिमितः प्राहुः योगन्तं पाण्डव न ह्यसन्न्याससङ्कल्पः योगी भवति कश्चन आरुरुक्षोर्मुनिर्योगं कर्म कारणमुच्यते योगरूढस्य तस्यैव तमः कारणमुच्यते यदा हीनेन्द्रियार्थेषु न कर्म स्वनुसज्जते सर्वसङ्कल्पसन्न्यासी योगारूढस्तदोच्यते उद्धरेदात्मनात्मानं नात्मानम साधयोत् आत्मैव ह्यात्मानो बन्धुः आत्मैनैव रिपुरात्मनः बन्धुरात्मात्मनस्तस्य येनात्मैव वात्मना जितः।
अनात्मनस्तु शत्रुत्वे वर्ततेऽत्मैव शत्रुवत् जितात्मनः प्रशान्तस्य परात्मा समाहितः शीतोष्णसुखदुःखेषु तथा मानस तथा मानवो ज्ञानविज्ञानवृत्तात्मा कुटस्थो विजितेन्द्रियः युक्त इत्युच्यते योगी समलोष्टाश्मकाञ्चनः सुहृन्मित्रान् सुहृन्मित्रार्युदासीनमध्यस्थद्वेष्य बन्धुषु साधुष्वापि च पापेषु समुबुद्धिर्विशेष्यते योगी युञ्जीत सततम् आत्मानं रह स्थितः एकाकीयत चित्तात्मा विराशीरपरिग्रह शुचौ देशे प्रतिष्ठाप्य स्थिरमासनमात्मनः नात्युच्चित्रं नातिनीचं शैलाजीनकुशोत्तरम् तत्रैकाग्रं मनः कृत्वा यथा चित्तन्द्रियक्रियाः उपविश्यासने युञ्जात् योगमात्मा विशुद्धये समङ्काय शिरोग्रीवं धारायत्नचलं स्थिरम् सम्प्रेक्ष्य नासिकाग्रं स्वं दिशश्चानवलोकयन् प्रशान्तात्म विगताभिः ब्रह्मचारिव्रते स्थितः मनः संयम्य माच्चित्तः चित्त युक्त आसीत मत्परः युञ्जन्नेवं सदात्मानं योगी यो योगी नयतमानसः शान्तिर्निर्वाणपरमां मत्संस्थामधिगच्छति नत्यश्नतस्तु योगोऽस्ति न चैकान्ततमास्नुतः न चातिस्वप्नशीलस्य जाग्रतो नैव चार्जुन युक्ताहारविहारस्य युक्तचेष्टस्य कर्मसु युक्तस्वप्नवबोधस्य योगो भवति दुःखः यदा विनयतं चित्तम् आत्मन्येवावतिष्ठते निःस्पृहः सर्वकामेभ्यः युक्त इत्युच्यते तदा यथा दीपो निवातस्थः निङ्गान्ते सोपमा स्मृता योगिनो यत चित्तस्य युञ्जतो योगमात्मनः यत्रो परमाते चित्तं निरुद्धं योगसेवया यत्र चैवात्मनात्मानं पश्यन्नात् पश्यन्नात्मानि तुष्यति सुखमात्यन्तिकै यतत् बुद्धिं ग्राह्यमतीन्द्रियं वेत्ति यत्र न चैवायं स्थितश्चलति तत्त्वतः यल्लब्ध्वा चापरल्लाभं मन्यते नाधिकं ततः यस्मिन् स्थितो न दुःखेन गुरुणापि विचाल्यते तद्विद्या दुःखसंयोग वियोगैयोगसंज्ञितम् स निश्चयेन योक्तव्यं योगो निर्वीण चेतसा संकल्पप्रभावात् कामान् त्यक्त्वा सर्वनशेषतः मनसैवेन्द्रियग्रामं विनियम्य समन्ततः शनैश्शनैरुपरमेत् बुद्ध्या गृहीतया आत्मसंस्थं मनः कृत्वा न किञ्चिदपि चिन्तयेत् यतो यतो निश्चरति मनश्चञ्चलमस्थिरं ततस्ततो
नियमय्यतत् आत्मन्येव वशं वसन्नयेत् प्रशान्त प्रशान्तमनस्सन् प्रशान्तमनसंह्येनं योगिनं सुखमुत्तमम् उपैति शान्तिरजसं ब्रह्मभूतमकल्मषं युञ्जन्नेवं सततं नाम योगी विगतकल्मषः सुखेन ब्रह्म संस्पर्शम् अत्यन्तं सुखम् अश्नुते सर्वभूतस्थमात्मानं सर्वभूतानि चात्मनि ईक्षते योगयुक्तात्मा सर्वत्र समदर्शिनः यो मां पश्यान्ति सर्वत्र सर्वं च मयि पश्यति तस्याहं न प्रणश्यामि स च मे न प्रणश्यति सर्वभूते स्थितै यो मां भजते एकत्वमास्थितः सर्वथा वर्तमानोऽपि स योगी मयि वर्तते आत्मोपमे ये न सर्वत्र समं पश्यति ये योऽर्जुन सक्त्वा सुखं वा यदि ना वा दुःखं स योगी परमो मतः अर्जुन उवाच योगैयोगस्त या प्रोक्तः साम्यन् मधुसूदन एतस्यहं न पश्यामि चञ्चलत्वत् स्थितं स्थिराम् चञ्चलं हि मनः कृत्स्न प्रमाथि बल बलवदृढं तस्याहं निग्रहं मन्ये वायुर्नेव सुधास्करम् श्रीभगवानुवाच संशयं महाबाहो मनो दुर्निग्रहं चलम् अभ्यासेन तु कौन्तेय वैराग्येन च गृह्यन्ते असं यातात्माना योगः दुष्प्रप इति मे मतिः पश्यात्मान् तु यतता शक्नो वाप्तुमुपायतः अर्जुन उवाच यत अति अतिश्रद्धयोपेतः योगाश्चलित मानसः अप्राप्य योगस्थस्थितं संगति कृष्ण गच्छति कच्चिन्नो भयविभ्रष्टः भ्रमिव नश्यति अप्रतिष्ठो महाबाहो विमूढो ब्रह्मणः पथि एतन्मे संशयं कृष्ण चेत्तुमर्हस्य शेषतः त्वद्धन्यः संशयस्यास्य चेता न ह्युपपाद्यते श्रीभगवानुवाच पार्थ नैवेह नामुत्र विनाशस्तस्य विद्यते न हि कल्याणकृत् कश्चित् दुर्गतिं तात गच्छति प्राप्य पुण्यकृताल्लोकन् उष्यत्व शाश्वतः समाः शुचिनां श्रीमतां गेहे योगिनः ब्रह्मष्टो विजायते यथा वा योगिनामेव कुले भवति धीमताम् यथाधि दुर्लभातरं लोके जन्म यदीदृशम् तत्र तं बुद्धिसंयोगं लभते पौर्वदेहिकं ततते च ततो भूयः संसिद्धौ कुरु नन्दन
पूर्वाभ्यासेन तेनैव ह्रियते ह्यनुशोषोऽपि सः जिज्ञासुरपि योगस्य शब्दब्रह्मति वर्तते प्रयत्नाध्यात मानस्तु योगी संशुद्धि किल्बषः अनेक जन्म संसिद्धः ततो याति परागतिम् तपस्विभ्योऽधिको योगी ज्ञानिभ्योऽपि मतोऽधिकः कर्मभ्याश्चाधिको योगी तस्मद्योगी भवार्जुन योगिनस् योगिनामापि सर्वेषां मद्गतेनान्तरात्मना श्रद्धावान् भजते यो मां समे युक्तमां समे युक्ततमो मातः। ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्याया योगशास्त्रे श्रीकृष्णार्जुनसंवादे आत्मसंयमयोगो नाम षष्ठोऽध्यायः। ॐ श्रीकृष्णार्पणमस्तु।